ॐ नमो भगवते वासुदेवाय नमः। ॐ विश्वं विष्णुः वषट्कारो भूतभाव्यभवता प्रभुः भूतकृता भूतवृत्ता भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतेः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवः अस्थारूह भूतादिः निधिः अव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभूः शम्भुः आदित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुष्यत्वष्टा अष्टविष्टः अष्टवीरो ध्रुवः अग्रहः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुटधाम पवित्रं मङ्गलं परम् ईशानः प्रारदः प्रारो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतेः आत्मवान् सुरेशः शररं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः दिशाकपिः अमेयात्मा सर्वयोग विनिश्रितः वसुः वसुमनः सत्यः सोमात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रूः विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः यस्थारूः वरारोः महातपः सर्वज्ञः सर्ववेदवानोः विश्वक सेनो जनार्दनः वेदो
वेद वेद अव्यंगो वेदांगो वेद वेत्ता कविः लोकाद्यच्छः सुराद्यच्छो धर्माद्यच्छः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रष्टम् चतुर्भुजः ब्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः नगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अभोगः शुचिः उर्जितः अतीन्द्रः संग्रहः सर्वोद्धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधुः अति इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीरो महाशक्तिः महाधुतिः अनिरदेश्य वपुः श्रीमान अमेयात्मा महादृढृग महेशवासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतेः मरीचिदः दमनो हंसः सुपैरो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मरसरः शास्ता विष्णुतात्मा सुरारिः गुरुः गुरुतमो दामः सत्यः सत्य पराक्रमः निमिषो अनिमिषः अस्त्रगविवाचस्पतिः उदारगीः अग्रवीः ग्रामरीः श्रीमान् न्यायो नेता समीररः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः संवर्तको वह्निः अनिलोदररेदरः सुप्रसादः प्रसन्नात्मा विश्वदेक विश्वभूक विभुः सत्कर्ता सत्कृतः साधुः जहनुः नरायरो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृता शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषहाय वृषभो विष्णुः वृषपर्व वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ऊजः तेजोदुत्तिः
स्थापनः रेदः अस्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्करधुतिः अमृतांशोद्भवो भानुः सविन्दु असुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवतनाथः पवनः पावनो अनलः कामः कामप्रीतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तजित एष्टो विशिष्टः विष्टेष्टः शिखण्डे नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुः महीधरः अच्युतः प्रथितः प्रारः प्रारदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अस्कन्दः अस्कन्दधरो धैर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकः ताररः तारः शूरः शौरी अजनेश्वरः अनुकूलः शतावर्तः पद्मे पद्मनिवेक्षरः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरावृतः महर्धिं वृद्धो वृद्धात्मा महाच्छो गरुध्वजः अतुलः सर्वभूमिमः समयज्ञो हवीरः हरिः सर्वलक्षणो लक्ष्मीवान् समितिञ्जयः वेक्षरोहितो मार्गो हेतुंह दामोदरसः महीधरो महाभागो वेगवान् अमितासनः उद्भवः स्थूभरो देवः श्रीगर्भः परमेश्वरः कररं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः अस्थानदो ध्रुवः परराद्वे परमया स्पष्टः तुष्टः पुष्टः सुवेक्षरः रामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्रारदः प्ररवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः रेतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वरक्षिरः विस्तारः स्थावरः स्थारोः प्रमारं बीजमव्ययम् अर्थो अनर्थो महाको
महाभोगो महाधनः अनिरविस्ररस्थविष्ठो अभूरधर्मयुको महामखः नक्षत्रनेमि अनक्षत्रे क्षमः क्षामः समिहनः यज्ञयज्ञो महेज्यश्च क्रतुः सत्रं शतं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुदोधः सदा सुखदः सुहृता मनोहरो जितक्रोधो वीरबाहुरविदारः स्वापनः स्वपशो व्यापी नैकात्मा नैककर्मकृता वत्सरो वत्से रत्नगर्भो धनेश्वरः धर्मगोवधर्मकृत धर्मिसदा सतक्षरमक्षरम् अवियाता सहस्रांशुः विधाता कृतलक्षरः गभस्तिनेमिह शाश्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृतगुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतवृद्धभोक्ता कपीन्द्रो भूरिदाक्षिरः सोमपूवामृतपः सोमः पुरुजित पुरुषोत्तमः विनयो जयः सात्वतः सन्धो दासारः सात्वतं पतेः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महुदधिशयोऽन्तकः अजो महार्वः स्वाभाव्यो जितामित्रः प्रबोधनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षेः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदैस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृतः महावराहो गोविन्दः सुशेरः कनकां गदे गुह्यो गम्भीरो गानो गुप्तचक्र गदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृगः शङ्करसरोऽच्युतः वरुरो वारुरो रेक्षः पुष्कराक्षो महासमनः भगवान् भगानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुधन्वाखण्डपरशुरदारुरुद्रवीरपदः देवीः सप्रेक सर्वदृक् व्यासुवाचस्पतिः अयोनिज त्रिसामसामगः सामनिर्वारं भेषजं भेषकः सन्न्यासकृतक्षमः
परायणम् शुभाङ्गः शान्तिदः अस्त्रष्टा कुमुदः कुवलेशयः गोहितो गोपते गोप्ता वृषभाक्षो वेषप्रियः अनिवर्ते निवृत्तात्मा संक्षिप्ता क्षेमकृत शिवः श्रीवत्वच्चाः श्रीवासः श्रीपतेः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयास्वरः स्वच्छः स्वङ्गः सतानन्दो नन्दिज्योतिरगरेश्वरः विजितात्मा विधेयात्मा शतकीर्तिच्छिन्न संशयः उर्देराः सर्वतः चक्षुरनेशः शाश्वतः स्थिरः भूषयो भूषरो भूते रविशोकः शोकनाशनः अर्चिष्यमानर्चितः कुम्भो विशुद्धात्मा विशुद्धनः अनिरुद्धो प्रतिरथः प्रधूनो मितविक्रमः कालनेमिनिः वीरः शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामेकान्तः कृतागमः अनिरदेश्च वपुरविष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मक्रेता ब्रह्मा ब्रह्मविवर्धनः ब्रह्मवेदा ब्रह्मरो ब्रह्मे ब्रह्मज्ञो ब्रह्मप्रियः महाकर्मो महाकर्मा महातेजा महोरगा महाक्रतुर्महायज्ञ महायज्ञो महाहविः स्तव्यस्तव प्रियः स्तोत्रम् स्तुतेः स्तोतारप्रियः पुरः पूरयिता पुण्यः पुण्यकीर्तेर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतेः सकृतेः सत्ता सद्भूतेः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुना भूतवासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो दृष्टो दुर्धरो अथा पराजितः विश्वमूर्ते महामूर्ते दीप्तमूर्ते अमूर्तिमान् अनेकमूर्तिरव्यक्ताः सत्तमूर्ते असताननः एकोनैकः शवः कः किं यत् तत्पद्मनोत्तमम्
राघवो भक्तवत्सलः सुवैरुवैरुहे माङ्गो वराङ्गः चन्दनाङ्ग देवीरः विषमः शून्यो धृताशैरचलश्चलः अमानिमानदो मन्यो लोकस्वामी त्रिलोकाद्रिक सुमेधामेधजो धन्यः सत्तमेधाधराधरः तेजो विशोधोतेधरः सर्वशास्त्रावृतंवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुरमूर्तेः चतुरबाहुः चतुरव्यूहः चतुर्गतेः चतुरात्मा चतुरभावः चतुर्वेदविदेकपात समावर्तो अनिवित्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराशावासो दुरारेः शुभाङ्गुलाकसारङ्ग सुतमतु सतं तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरं सुन्दो रत्नभावः सुलोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वबीजजये सौवैरविन्दोरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिदा कुमुदः कुन्दरः कुन्दः परजन्यपावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिचत्रुतापनः न्यग्रोधो औदुम्बरो अश्वत्थः चारुराङ्ग्रानिषूदनः सहस्रार्चे सप्तजिह्वाः स्वपतैदाः सप्तवाहनाः अमूर्तिरनघनो अचिन्त्यो भयकृतभयनाशनः आरोहाभ्रियताक्रेशः स्थूलो गुरवृन्नेरगुरो महान् अधृतः स्वाधृतः स्वास्ययः प्रागवंशो वंशवर्धनः वारवृतकथितो योगी योगेशः सर्वकामिदः आश्रमः समरः सामः सुपैरो वायुवाहनः धनुराधरो धनुरवेदो दण्डोदम एतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अरः प्रियकृतप्रीतिवर्धनः विहाय स्वगतिरज्योतिः सुरुचिरभूतभुगविभुः रविरविरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुगभोक्ता सुखदो नैकजो ग्रजः अविरविरन्य
पुण्यः सदा मर्षे लोकदेष्टानमदभूतः सनाथ सनातन्तमः कपिलः कपिरव्ययः स्वस्तितः स्वस्ति कृत स्वस्ति स्वस्ति भूक स्वस्ति दक्षिरः औरद्रः कुण्डले चक्रे विक्रम्योरजिता शासनः शब्दातेग शब्दशः शिशिरः सर्वरेकरः अक्रूरः पेशलो दक्षो दक्षिरः क्षौमिरंवरः वेदोत्तमो वेदभयः पुण्यश्रवरकीर्तनः उत्ताररो दोषकृतेः पुण्यो दोषस्वप्रनाशनः वीरहारक्षरः सन्तो जीवनपर्वस्थितः अनन्तरूपो अनन्तश्रेयः जितमन्यो अभयापः चतुरस्रो गम्भीरात्मा वेदिषो व्यादिषो दिशः अनादिरभूरभूवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादेह भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः शतपथाचारः प्रारदः प्रवरपरः प्रमारं प्रारनिलयः प्रारवृता प्रारजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वतरुषतारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञन्दो यज्ञवाहनः यज्ञवेता यज्ञकृता यज्ञभूक यज्ञसाधनः यज्ञान्तक्रेता यज्ञगुह्यं मन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः साम्यगायनः देवकी नन्दनः स्पृष्टा क्षिते सह पाप नाशनः शङ्खविन्नदके चक्रे सर्गन्मागधाधरः रथं गपारेरक्षोभ्यः सर्वप्रहरायुधा ॐ नमः इति वनमाले गदे सर्गे शङ्खे चक्रे च नन्दके श्रीमान् नारायणो विष्णुः वासुदेवो अभिरक्षतु।